चाणक्यनीतिः अष्टमभागः गूढम् च मैथुनम् धार्ष्ट्यम् काले काले च सङ्ग्रहम् अप्रमत्तमविश्वासम् पञ्चशिक्षे च वायसा बह्वाशी स्वल्पसन्तुष्टः सुनिद्रो लघुचेतनः स्वामिभक्तिश्च शूरश्च षडेते शानतो गुणाः शुश्रान्तोऽपि वहेद्भारम् शीतोष्णम् न च पश्यति सन्तुष्टः चरते नित्यम् त्रीणि शिक्षे च गर्दभ अर्थनाशम् मनस्तापम् गृहे दुश्चरितानि च नीचवाक्यं चापमानम् मतिमान्ना प्रकाशये सन्तोषः त्रिषु कर्तव्यः स्वदारे भोजने धने त्रिषु चैव न कर्तव्यः अध्ययने जपदानयोः विप्रयोर्विप्रवह्ण्योश्च दम्पत्योः स्वामि भृत्ययोः अन्तरेण न हलस्य वृषभस्य च तुष्यन्ति भोजने विप्राह घनगर्जिते साधवः परसम्पत्तौ खलः परविपत्तिषु उपर्जितागये बि रक्षण तटाकोदर संस्था परीवाह इवांस स्वर्गस्थिता ह जीवलोकेिना देहे दानप्रसङ्गो मधुरा च वाणी देवार्चनम् ब्राह्मणतर्पणम् च अत्यन्तकोपः कटुका च वाणी दरिद्रता च स्वजनेषु वैरं नीचप्रसङ्गः कुलहीनसेवा चिह्नानि देहे नरकस्थितानाम्